सर्वाङ्गे स्नानं जलस्नानानि पञ्चामृतं पञ्चनद्याः सरस्वतीमपि सुदशा भविष्यताः पञ्चनद्याः सरस्वती परा शुद्धोदस्नानं शुद्धवालाय शुद्धमणिवालय आसनाः सेताय सेताय चूर्णतिरुदाय पशुपते नमः। शुद्धोदस्नानं ते वस्त्रम् उपवस्त्रं समर्पयामि। सर्वेभ्यो देवताभ्यो एक बड़ा कलावा ले लीजिए, एक बड़ा कलावा ले लीजिए। सब मेहमान का हाथ लगाइए, वहाँ से चालू करिए और यहाँ तक क्षेत्रपाल तक देवी देवताओं का चढ़ सबका हाथ लगाइए। बड़ा कलावा कर लीजिए। ऐसे भक्तिमाने स्वाध्यो मनसा देवता देवस्त्रं जुवा जुवालाः परिविधि भक्तिमाने स्वाध्यो मनसा दीर्घयन्तः वस्त्रं समर्पयामि। उग्र सर्वेभ्यो देवताभ्यो नमः। वस्त्रं समर्पयामि। वस्त्रं ते जुवा जुवाताः परिविधि भक्तिमाने स्वाध्यो मनसा देवयन्तः वस्त्रं समर्पयामि। वहाँ से चढ़ाइए पंडित जी, वहाँ से यहाँ तक क्षेत्रपाल देवी देवताओं पर रख दीजिए। यहाँ चढ़ चढ़ा, सबका चढ़ गया बस। आप यजमान सभी एक दूसरे के हाथ टच कर लीजिए। प्रधान यजमान एक चरण लगा रहे हैं, आप सभी लोग पूजा कर रहे हैं बैठे बैठे। ओम हरिवार गंधद्वारं धुराधुरं गंधद्वारं ते गंधान्ते क्षतम अच्छाम। ओम अच्छतम अच्छन्नं विवदन्ते प्रियाः तु अनुजतस्त्र अच्छतम समर्पयामि। भूर्वाचा सर्वेभ्यो देवताभ्यो अच्छतं ते पुष्पम पुष्पमाला मौखरी प्रतिमोदक पुष्पदे माल्यार्पण पुष्पाणि समर्पयामि। पुष्पालान्ते अबीर गुलाल अबीर है गुरु है पर्यंत बाहुचाय है कि परिवार विभाग पुनरबीर सुगंधि तैलम सुगंधि तैलम त्र्यंबकं यजामहे सुगंधि पुष्टिवर्धनम् उर्वारुकं बंधनात् मृत्यु सुगंधि तैलम समर्पयामि। ये जो पवी चढ़ा दिए पंडित जी, आप हाथ लगा लीजिए यजमान के, आप चढ़ा दिए पांच पांच जगह कलश, ओंकार, नवग्रह, प्रधान देवता और क्षेत्रपाल देवता, पांच जगह ले लिए, हाथ लगा लीजिए। ओम यज्ञोपवीतं ब्रह्मोपवीतं ऐसे चढ़ाते हैं, फैला फैला के तब तक। हाँ, ऐसे उठा दो, ऐसे उठा दो, ऐसे चढ़ाते हो। हाँ, ऐसे चढ़ाओ, बहुत देर लगाओ। बस ऐसे ऐसे रख दो।